गजवक्त्रं चतुर्भुजं लंबोदर पंचमं च षष्ठं विकटमेव च सप्तमं विघ्ननाशं च दुर्मरणं तथाष्टमम्। जय हो। जय हो कोटना सिद्धिविनायक। दशमं तु विनायक द्वादशं तु गजानन। अरे द्वादश सैतानि नामानि अरे प्रभु जी अरे संहितानि नामानि त्रिसंयमय पठे हो विद्यार्थी लभते विद्या धनार्थी लभते धना पुत्रा जपित गणपति स्तोत्रं सर्वभिर्मासे फलं लभे हरे अष्टाभ्यो ब्राह्मणे व्यस्य लिखितवाय समर्पये भवे सर्वा गणेश सिया प्रसादत। जय हो। आओ હવે આપણે માતાજી ઉપર અભિષેક કરવાનો માં ભગવતી જગદંબા કુળદેવીનું મનની અંદર દરેકે સ્મરણ કરવાનું।